నారాయణీయం దశకం 31 ప్రీత్యా దైత్యస్తవ తనుమః ప్రేక్షణాత్ సర్వతాపి త్వామారాధ్యన్నజితరచయన్నంజలిం సంజగాద మత్తః కింతే సమభిలషితం విప్రసూనో వదత్వం విత్తం భక్తం భవనవమవనీం వాపి సర్వం ప్రదాస్యే తామక్షీణాం బలిగిరముపాకర్ణ్య కారుణ్యపూర్ణో व्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते तस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सतृप्यन् यस्माद्दर्पात्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमद तदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टफैर्नापि तुष्येत् युत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिन प्रेरणात्तं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यामेव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्द्यावल्या निजदयतया दत्तपाध्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत् तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुः ऋषयः सामरः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि चतुपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षाद् सुबहुनृते केचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिवृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा ते तपातालमापुः पाशैर्बद्धं पतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्ने प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तु स्वयमुपगतो मानयन्नस्तवित्वां दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वा गृह्णः बलिं तं विप्रैसन्तानितमखवरः पाहि वातालये स नारायण अखिल गुरो भगवन् नमस्ते।